हरि ओं श्रीगुरुभ्यो नमः। श्री सीतालक्ष्मण शत्रुघ्नसमेत श्रीरामचन्द्रस्वामिने नमो नमः। श्रीमद्वाल्मीकिरामायणं सुन्दरकाण्डं त्रिचत्वारिंश सर्ग सुग्रीवविजयोद्घोषणम्। ततः स किङ्करान् हत्वा हनुमान् ध्यानमास्थितः। वनं भग्नं मया चैत्यः प्रासादो न विनाशितः। तस्मात् प्रासादमप्येवम् इमं विध्वंसयाम्यहम् इति सञ्चिन्त्य मनसा हनुमान् दर्शयन् बलं चैत्यप्रासादमाप्लुत्य मेरुशृङ्गमिवोन्नतम् आरुरोह कविश्रेष्ठो हनुमान् मारुतात्मजः। आरुह्य गिरिसङ्काशं प्रासादं हरियूतपः। बभौ सुमहातेजाः प्रतिसूर्य इवोदितः। सम्भ्रदृश्य चतुर्दर्शं चैत्यप्रासादमुत्तमम् हनुमान् प्रज्वरन् लक्ष्म्या पारियात्रोपमोऽभवत्। स भूत्वा सुमहाकायः प्रभावान् मारुतात्मजः। पुच्छमास्फोटयामास लङ्कां शब्देन पूरयन्। तस्या स्फोटितशब्देन महदा श्रोत्रघातिना पेदुर्विहङ्गमास्तत्र चैत्यपालाश्च मोहिताः। अस्त्रविजयतां रामो लक्ष्मणश्च महाबलः। राजा जयति सुग्रीवो राघवेणानुपालितः। कौसलेन्द्रस्य दासोऽहं रामस्य कृष्णकर्मणः। निहन्ता शत्रुसैन्यानां हनुमान् मारुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिफलं भवेत्। शिराभिश्च प्रहरतः पादपैश्च सहस्रशः। दर्शयित्वा पुरीं लङ्काम् अभिवाद्य च मैथिलीं गमिष्यामि समृद्धार्थो विशदां सर्वरक्षसाम्। एवमुक्त्वा विमानस्तः चैत्यस्तान् हरियूतपः। ननाद भीमनिर्घ्रोधा राक्षसां जनयन् भयं। तेन शब्देन महदा चैत्यपाला शतं युहो गृहीत्वा विवधानस्त्रान् प्रासान् खड्गान् परश्वथान्। विसृजदुन्दो महाकाया मारुतिं पर्यवारयन्। विचित्राभिर्गदाभिस्ते परिगैः काञ्चनाङ्गदैः आजग्नोर्वानरश्रेष्ठं बाणैश्चाश निसन्निभे। आवर्ता इव गङ्गायाः तोयस्या विपुलो महान्। परिक्षिप्य हरिश्रेष्ठं स बभो राक्षसं गणः। ततो वातात्मजः क्रुद्धो भीमरूपं समास्थितः। प्रासादस्य महाग्रस्य स्तम्भं हेमपरिष्कृतम् उत्पाटयित्वा वेगेन हनुमान् पवनात्मजः। ततस्तं भ्रामयामास शतधारं महाबलः। तत्र चाग्निः समभवत् प्रासादश्चाप्यदह्यताम्। दह्यमानं ततो दृष्ट्वा प्रासादं हरियूतपः पुनस्तं भ्रामयामास शतधारं महाबलः। स राक्षसशतं हत्वा वज्रेणेन्द्र इवासुरान्। अन्तरीक्षे स्थितः श्रीमान् इदं वचनमब्रवीत्। मादृशानं सहस्राणि विसृष्टानि महात्मनां बलिनां वानरेन्द्राणां सुग्रीववशवर्तिनाम् अडन्ति वसुधां कृष्णां वयमन्ये च वानराः। दशनागबला केचित् दशगुणोत्तराः केचिन्नागसहस्रस्य बभूस्तुल्यविक्रमाः। सन्धिचौघबला केचित् शतगुणोत्तराः वैनदेयबला केचित् आयुबलोपमाः। अप्रमेयबलाश्चन्ये तत्रासन् हरियूतपाः ईदृग्विधैस्तो
हरिभिर्वृदो दन्तनखायुधैः सदै शतसहस्रैश्च कोटिभिरुयुधैरपि आगमिष्यति सुग्रीवः सर्वेषां वो निषूदनः नेयमस्ति पुरीरङ्गा न यूयं न च रावणः यस्मादिक्ष्वाकुनाथेन बद्धं वैरं महात्मना। इति श्रीमद् रामायणे सुन्दरकाण्डे 43 सर्गः। हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे। सर्वं श्रीकृष्णार्पणमस्तु।